सप्तजिह्वा सप्तैदा सप्तवाहनः अमुत्तिरवयोचित्यवरयः अनिपुरशस्त्रौलभ्यनमृत्युर्मः अच्युतस्वस्वाश प्राङ्गं शोभं शवर्धनः बालवृत्कजो योगी योगी शस्त्रकामदः अष्टमष्टमनक्षामश्रमधनुवायुवाहनः तरो धनुर्वेदो दण्डो दमितादमः अपराजित सर्वदहो नयन्तानयमो यमः सत्त्ववासात्विक सत्य सत्यधर्मपरायणः अभिप्रायाभ्यरोराभ्यतिरक्तनः विहारसरति ज्योतिषुरविहितबुद्धिको रविर्विलोचन सूर्य सवितारविलोचनः अनन्तौ दुर्गोप्तासुतो नयतोऽयः नैतिकसदामक्षी लोकाधिष्ठानमद्भुतः सनातनतन्तमः कपिलकपिलव्ययः स्वस्ति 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 विभुतदक्षिणः अरौद्रकुण्डली चक्री विद्यमूर्तितशासनः शब्दादिग शब्दसः शिशिरः शर्वरीकरः अक्रूरप्रेषणो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीलवय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनं पर्यवसितः अनन्तरूपो नन्दाश्रीमुजमनुप्रयामः चन्द्रश्रोकवीरात्मा विदिशो व्यादिशो दिशः अनादिभूतो लक्ष्मीर्योजुषाङ्गदः जन्मोदर जन्मादिभूयो भीमपराक्रमः आकारणीयो दाता पुष्पः सागराग्रहः उद्भवसत्पदाचार्य प्राणप्रणवमनः प्रमाणप्राणलय प्राणवृत्प्राणजीवनः सर्वं तत्त्वविवेकात्मा जन्मबुद्धिराधिकः पूर्ववस्वसदुष्टार सविता प्रपितामहः यज्ञो यज्ञपतिर्वज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञवृद्धेयकृत्यग्नि यज्ञमुख्ययज्ञसाधनः यज्ञाचकुर्यज्ञवन्नमः आत्मयोनि स्वयंजातो वैखानस्सामगायनः देवकीनन्दनस्रष्टाक्षितिशापापनाशनः शङ्खबृन्नदहि चक्रीशाङ्गधर्मगदाधरः तराङ्गपाणि रक्षोभ्य सर्वप्रहरणायनः शङ्खबृन्नदहि चक्रीशाङ्गधर्मगदाधरः तराङ्गपाणि रक्षोभ्य सर्वप्रहरणायनः श्रीसर्वप्रहरणायो नमैति परमानि गदिशाङ्गी शक्ति चक्री चनन्दकी श्रीमन्नारायणो देवो वासुदेवो परमानि गदिशाङ्गी शक्ति चक्री चनन्दकी श्रीमन्नारायणो विष्णु वासुदेवो विरक्षतु वासुदेवो विरक्षतु ओम नमः इति दण्डं दण्डीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं यद्विष्णुया नित्यं